सर्वाभ्यो देवताभ्यो नमः महालक्ष्मी नमः एकार्तदीपं संदर्शयामि धूपदीपानन्तरं अमृतमत्सो अमृतोपस्करणमसि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा आवाहिताभ्य सर्वाभ्यो देवताभ्यो नमः भक्ष्य भोज्यं नैवेद्यं निवेदयामि पंचफल महानैवेद्यं निवेदयामि समस्तोपचारान् समर्पयामि पूगीफल समायुक्तं नागवल्लीदलेयुतं कर्पूरचूर्ण संयुक्तं ताम्बूलं प्रदीप्यताम् धनं दुर्योधनं बलो ॐ महादेव्येज विद्महे विद्मपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् अवाहिताभ्य सर्वाभ्यो देवताभ्यो नमः कर्पूरमङ्गलनीलाजनदीपं सन्दर्शयामि नीलाजनान्तरम् आदरेजं समर्पयामि परिमलपत्रपुष्पाणि समर्पयामि ॐ योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति असौ वेदवन्नपामायतनम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यस्य संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् प्रतिष्ठिताम् वेद नमो वयम् वै श्रवणाय कुर्महे समे कामान् काम कामाय मत्यो कामे
सर्वे श्रवणाय महाराजाय नमः महालक्ष्मी नमः वेदोक्त